अथ श्री पृथ्वी गीता अष्टमोऽध्यायः मानव धर्मयोगः। पृथ्वी माता उवाच शृणुत मे वचः पुत्राः सर्वभूतहिते रतं मानवत्वस्य रहस्यं वक्ष्यामि हितकाम्यया। न देहो मानवो कुर्यात् न जन्म न कुलोद्भव सदाचार समायुक्तो मानवः परिकीर्तितः। सत्यं दया क्षमा शान्ति सेवा चैव परस्परम् एतौ मानव धर्मस्य मूलमाहुर्मनीषिणम्। न मे प्रियः सयो लोके केवलं स्वार्थमिच्छति प्रियः समे सदा पुत्रो यः सर्वहितमाचरेत्। यथा सूर्यप्रकाशेन सर्वान् पालयति समं तथा मानव जातिश्च समदृष्टिर्भवेद्यः। न जातिर्न च वर्णोऽस्ति न भाषा न च देशता मम पुत्रेषु सर्वेषु समानत्वं प्रतिष्ठितम्। एकेव धरणी माता एकमेव नभस्तथा एकः सूर्यः प्रभुः सर्वेषां कुतो भेदो मनुष्ययो। यो भेद कुरुते मूढो मातृभावं विहाय च स दुःखेमधिगच्छेत स्वकृते कर्मबन्धनेः। मदीयं वचनं श्रुत्वा सर्वे भ्रातर एव हि परस्परं समालोक्य प्रेम्णा जीवनमाचरेत्। अहिंसा परमं तेजः प्रेमे परमायुधम् दया परम धर्मश्च मानवस्य विशेषतः। न हिंसात् किंचिदप्यत्र पशुपक्षिणमेव वा सर्वे ममात्मजाः पुत्राः जीवनस्य सहोदराः। वृक्षोऽपि जीवति पुत्रो नदी जीवति पुत्रवत् गिरयो मे महापुत्राः सागराश्च तथैव हि। यः प्रकृतिं समादृत्य रक्षति श्रद्धयान्वितः स मे हृदये सम्भूतः सत्यपुत्र इति स्मृतः। अन्नं मे प्रसवो दिव्यः जलं मे जीवनामृतम् तयोर्नाशं न कुर्वीत मानवः शुभकाङ्क्षया। लोभेन मोहवशतो यो भूमिं द्वेषयेदिह स एव दुःखमाप्नोति रोगरूपेण कर्मणा। यथा बीजं तथा वृक्षो यथा कर्म तथा फलम् अयं नियमो नित्यः सृष्टेः संतानपालकः। शुभकर्म रतः पुत्रः शुभे फलमवाप्नुयात् अशुभे रतः सदैव दुःखभागी भविष्यति। न धनं न च वैराज्यं न कीर्तिर्न सम्पदः धर्महीनस्य लोकेऽस्मिन् रक्षणं कर्तुमर्हति। धर्मो हि मानवस्येकः सखा मार्गप्रदर्शकः। धर्मे स्थित्वा सुखं यान्ति धर्मात् भ्रष्टो विनश्यति। सत्येन धार्यते लोकः प्रेम्णा तिष्ठति मेदिनी। दयया पूज्यते चित्तं समयात् शान्तिराप्यते। न कश्चित् परो लोके न कश्चिदस्ति वै रिपुः अज्ञानमेव वैरस्य मूलमित्यवधारय। ज्ञानदीपं समादाय हृदि प्रेमे समाश्रयः ततो नश्यन्ति ते सर्वे द्वेषमोहान्धकारकाः। मदीयं नाम संकीर्त्य न केवलं फलमश्नुते मदीयव्रतमाचर्य तदा पुण्यफलं लभेते। पृथिवी मातर्मालोक्य सर्वभूतहिते रतः नित्यं सेवा प्रकुर्वीत समे भक्तः प्रियो मतः। मानवो मानवं दृष्ट्वा निन्दां नैव समाचरेत् गुणदृष्ट्या निरीक्षेत सर्वेषां मङ्गलं चरेत्। अयं लोकः कर्मभूमिः शिक्षा भूमिरियं शुभा अत्रैव मानवो भूत्वा देवत्वं समाप्नुयात्। एममे वचनं श्रुत्वा
सत्यधर्मपरायणः ते भविष्यन्ति लोकेऽस्मिन् दीपवत् मार्गदर्शकः इति ते कथितं पुत्र मानव धर्मलक्षणम् एतद् ज्ञात्वा सुखं यात पृथ्वी पुत्र न संशयः इति श्री पृथ्वी गीतायां मानव धर्म योगो नाम 8मो अध्यायः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः।